Good morning, sir. Good morning, bro. Ini lah. Kemarin dia bicara. Thank you.
धर्मेण विदोहति एतावानस्य महिमा तस्मात् जातयाम्भयेयं ब्राह्मण्यनयन्तः देवानां मनिषाणां मनिषाणां नमस्कारश्वतगो शिवमच्युतं नाग्येयं विश्वात्मानं अनन्तमं ययं कविगो समुद्रे शाप्यथो मुखम् अथोरमुपरितिष्ठति विश्वस्यानुपमास्य शिखाया मध्ये परमायणाय विद्महे वासुदेवो विक्रमणे धिक्षियन्ति भुवनानि विश्वमीहेते विद्मरजसे पृथिव्या विष्णो स्वः क्षितिगो सुजनिमा चकारालिङ्गौ पुष्टिरक्षीतसमन्मातरम् पुनः पञ्चत्रयवसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी हिरण्यगर्भिणी देवी प्रसोदिताधरणी महाप्यनिष्ठा शृङ्गयज्ञे विभीषणी इन्द्रदेवीं महीं देवीं माधवीं माधवप्रियवल्लभामुद्धरायै विद्महे सर्वदित्यै च धीमत्रीमजूर्या अभिजीवेन सर्व इच्छमामही ृतवती सवितराधिपत्यनाथः सूर्यामनोता बृहस्पतिर्य प्रतिष्ठत् भूयात्योऽस्मान् वेष्टियञ्जमये गृहे बृहस्य निधिर्हितः ततो नो देहि जीवसि माखणम् भवत्ये जगावते ब्रह्मकोशम् ब्रह्मप्रपद्य ॐ प्रपद्ये अन्तरिक्षम् न गुरुमन्तरम् बृहदग्नयः पर्वता चित्तेजो दधातु मयि मेधा मयि प्रजा मयि सूर्यो भ्राजो दधातु सिन्धुः पृथिवी उदद्योः प्रजानश्चित्रा भुवदूती सदा मृधः सत्यो मदानाम् मनोहिष्ठो मत्सदन्धसः ज्योतिभिः प्रयस्तु भर्णा उपसेदुरिन्द्रम् प्रियमेधारयाभिप्रजनगो प्रत्यक्षम् ब्रह्मासि एव प्रत्यक्षम् मन्ये सर्वान् कामाकाशाद्वायुः प्रजा प्रजायन्ते आत्मानमुच्छम् प्रतिष्ठाभ्येदेति चेत् वेदानमेन प्राणवम् ज्ञानाख्येव कल्मिमानि भूतानि जायता ब्रह्म विज्ञानस्वामो ब्रह्मेदी शीता
अजायमानो बहुधा विजायते तस्य यो देवेभ्यो जातः नमो लताय ब्रह्मणे नमः ब्रह्मणे नमः